सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। नोबेल् प्रशस्तिविजेता CV रामन् वर्यः बेङ्गळूरुनगरे किञ्चन संशोधनकेन्द्रं संस्थापयितुम् ऐच्छत्। तदर्थं विविधासु पत्रिकासु विज्ञापनं दत्तं। शताधिकाः आवेदनम् अपि अकुर्वन्। प्रथमे चक्रे षण्णां चयनं कृतम्। अन्तिमस्य चक्रस्य सन्दर्शनं रामन्वर्यः एव कुर्यात् इति निश्चितम्। तं विषयं ज्ञात्वा ते षडपि अभ्यर्थिनः सन्तुष्टाः अभवन्। अनेन व्याजेन वा रामन्वर्येण मेलितुं शक्यम् इति। रामन्वर्यः षण्णाम् अपि सन्दर्शनं कृत्वा तेषु त्रीन् चितवान्। तेभ्यः षड्भ्यः अपि यातायातव्ययं दातुं तत्सम्बद्धम् अधिकारिणम् असूचयत् सः। सर्वे अभ्यर्थिनः प्रवासव्ययं स्वीकृतवन्तः। सायङ्कालः सन्निहितः। रामन्वर्यः गृहं प्रति प्रस्थितः। तदा मार्गे एकस्मिन् पार्श्वे कश्चित् युवकः दृष्टः। तं दृष्ट्वा रामन्वर्यः अचिन्तयन्, अयं सः एव युवकः यश्च प्रातः सन्दर्शनाय आगतवान्। अयं तत्र चितः न स्यात्, अतः पुनः एकम् अवकाशं प्रष्टुं निरीक्षमाणः स्यात् इति। सः युवा रामन्वर्यम् उपसर्प्य नमस्कृतवान्। रामन्वर्यः, वत्स, त्वं सन्दर्शेन न चितः। तव ज्ञानं न पर्याप्तं। सम्यक् अभ्यस्य अग्रिमचक्रे यतस्व इति उक्त्वा ततः अग्रे गन्तुम् उद्यतः। तावता सः युवकः अवदत्, श्रीमन्, अवकाशं प्रष्टुं न आगतः अहं। भवदीयेन संशोधनकेन्द्रेण मम यातायातव्ययः प्रदत्तः, किन्तु दोषेण 7 रूप्यकाणि अधिकानि दत्तानि सन्ति। यद्यपि अहं सम्बद्धाधिकारिणं सूचितवान्, तथापि सः पुनः प्रतिस्वीकृतवान् न। अधुना व्ययपुस्तके गणना लिखिता वर्तते, अतः तत् धनं भवानेव स्थापयतु। न कापि चिन्ता इति अधिकारिणा उक्तम्। किन्तु तत् अधिकं धनं मह्यं मास्तु। रामन्वर्यः क्षणं यावत् तस्य मुखमेव निर्निमेषं दृष्ट्वा हस्तं प्रसार्य तानि 7 रूप्यकाणि स्वीकृत्य कोशे संस्थाप्य, भोः वत्स, श्वः 10 वादने कार्यालये मिल इति उक्त्वा ततः अग्रे अगच्छत्। युवकेन किमपि न अवगतं, तथापि अनन्तरदिने सः उक्ते समये रामन्वर्यम् अपश्यत्। तदा रामन्वर्यः अवदत्, वत्स, त्वं भौतशास्त्रस्य परीक्षायाम् अधिकाङ्कान् प्राप्तवान् न स्याः, किन्तु परिशुद्धतापरीक्षायां सफलः असि। परिशुद्धता अतिदुर्लभा। अहं त्वन्निमित्तम् इतोपि एकं पदं सर्जयिष्यामि। तत्र त्वम् आत्मानं योजय इति। सः एव युवा भाविनीकाले विश्वस्तरे ख्यातः वैज्ञानिकः समभवत्। तस्य नाम अस्ति सुब्रह्मण्यं चन्द्रशेखरः इति।